श्रीलक्ष्मी कवचम्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः, नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी, रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु, विशालाक्षी योगमाया कौमारी चक्रिणी तथा, जयदात्री धनदात्री पाशाक्षमालिनी शुभा, हरिप्रिया हरिरामा जयङ्करी महोदरी, कृष्ण परायणा देवी श्रीकृष्ण मनमोहिनी, जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी, सुगदा मोक्षदा देवी चित्रकूटनिवासिनी, भयं हरतु भक्तानां भवबन्धं विमुञ्चतु, कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुक्तः, त्रिसन्ध्यमेकः सन्ध्यं वामुच्यते सर्वसङ्कटात्, कवचस्यास्य पठनं धनपुत्र विवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिक्यं रोचना कुङ्कुमेन तु, धारणाद्वलदेशे च सर्वसिद्धि भविष्यति, अपुत्रो लभते पुत्रं धनार्थे लभते धनं, मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः, गर्भिणी लभते पुत्रं वन्द्या च गर्भिणी भवेत्, धारयेद्याति कण्ठे च अथवा वामबाहुके, यः पठे नियतो भक्त्या स एव विष्णु वद्भवेत्, मृत्युव्याधिभयं तस्य नास्ति किञ्चिन् महीतले, पठेद्वा पाठयेद्वापि शृणुयाच्छावयेदपि, सर्वपापविमुक्तस्तु लभते परमां गतिं, सङ्कटे विपते घोरे तथा च गहने वने, राजद्वारे च नौकायां तथा च रणमध्यतः, पठनाद्वारणादस्य जयम् आप्नोति निश्चितम्, अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यपि, सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं, शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्रतः, सर्वान् कामान् आप्नोति सर्वबन्धाद् विमुच्यते, मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि, रोगी रोगाद् विमुच्येत पठनात्मानसमध्यतः, लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके, स्थापयेन्नियतं गेहे नागृचौरभयं क्वचित्, शृणुयाद्वारणयेद्वापि पठेद्वा पाठयेदपि, यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः, बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी, आद्याशक्तिः सदा लक्ष्मीर्भक्तानुग्रहकारिणी, धारके पाठके चैव निश्चला निवसेद्भुवम् इति श्रीलक्ष्मी कवचम्।